जय श्री कैसेट कंपनी प्रस्तुत करते हैं पंडित संतोषम जी के स्वर में मार्कंडे पुराण अंतर्गत संपूर्ण दुर्गा सप्तशती, कील कवच, अर्गला सहित संपूर्ण 13 अध्याय एवं सिद्ध कुंजिका स्तोत्र। अथ देव्याः कवचम्। ओमस्य श्रीचण्डी कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीचामुण्डा देवता अङ्गन्यासोक्ता मातरो बीजं दिगबन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डे उवाच। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां जनकस्य चिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच। अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुसुमाण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ताः शरणं गताः न तेषां जायते किञ्चिदशुभं रणसङ्कटे। नापदं तस्य पश्यामि शोकदुःखभयं नहि ऐस्तु भक्त्या स्मृता नूनां तेषां वृद्धिः प्रजायते। ये त्वां स्मरन्ति देवेशे रक्षसि तान् संशयः। प्रीतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा शर्वाभरणभूषिता इत्येता मातरः शर्वा सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढा दिव्यः क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मुशलायुधां कैटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च
शारङ्मायुद्धमुत्तमां दैत्यानामदेहनाशाय भक्तानामभयाय च धारयन्त्यायुधानित्थां देवानां च हिताय वै नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामेन्द्रे आग्नेयामग्निदेवता दक्षिणे बतु वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेद् वायव्यां मृगवाहिनी उदिच्यां पातु कौमारी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् दधस्ताद्वैष्णवी तथा एवं 10 दिशो रक्षेत् चामुण्डा शववाहना जया मे चाग्रतः पातु विजया पातु पृष्ठितः अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिनी रक्षेत् दुमामूर्धनि व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षेद् यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोतयोर्द्वारवासिनी कपोलौ कालिका रक्षेत् कर्णमूले तु साङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षि चिबुकं रक्षेद् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठे नलिकां नलकूबरी स्कन्धयो खड्गिनी रक्षेद् बाहु मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् दम्बिका चाङ्गुलेषु च नाखाङ्क्षूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी स्तनौ रक्षेन्महादेवी मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिका मेढ्रं गुदे महिषवाहिनी कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जङ्घे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फयोर्नारसिंही च पादपृष्ठे तु तेजसी पादाङ्गुलेषु श्रीरक्षेत्
पादाधस्तलवासिनी नखांदंष्ट्राकराली च केशांश्चैवोर्ध्वकेसनी रोमकूपे सुकौवेरी त्वचम्बागीश्वरी तथा रक्तमज्जावशामांसा न्यस्थिमेदांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पदमावते पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखे नखज्वाला मभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षेन्मे धर्मधारिणी प्राणापानौ तथा व्याना मुदानं च शमानकां वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च सवदे स्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा आयुरक्षतु वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानां सुभता रक्षेन् मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वथा स्थिता रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु यदिच्छेषु भवात्मनः कवचेनावृतो नित्यां यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सर्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितां परमेश्वर्यमतुलां प्राप्स्यति भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामे स्वपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभां यः पठेत् प्रयतो नित्यां त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेद्वर्षशतं साग्रमपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिं चापि यद्विषाम् अविचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराखेचराश्चैव
जलजाश्चोपदेशिकाः सहजा कुलजा माला डाकिनी साकिनी तथा अंतरिक्षचरा घोड़ा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालाः कुसुमाण्डाभैरवादयः नश्यन्ति दर्शनात्तस्य कवचे हृदि संस्थिते मानो नतिर्भवेत् राज्ञस्तेजो वृद्धिं करं परां यशसा वर्तते सोऽपि कृतिमण्डितभूतले जपेत् सप्ततिं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते सशैलवनकाननां तावत्तिष्ठति मैदिन्यां सन्ततिः पुत्रपौत्रिके देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभां प्राप्नोति पुरुषो नित्यां महामाया प्रसादतः लभते परमं रूपां शिवेन सह मोदते। ॐ श्रीदेव्याः कवचं सम्पूर्णम्। अथ अर्गलास्तोत्रम्। ॐ श्री अर्गलास्तोत्रमन्त्रस्य विष्णुर्ऋषिः अनुष्टुप्-छन्दः श्रीमहालक्ष्मीर्देवता श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डे उवाच ॐ जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमोऽस्तुते। मधुकैटभविद्रावी विधातृवरदे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि महिषासुरनिर्नाशी भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि रक्तबीजवधे देवी चण्डमुण्डविनाशिनी। रूपं देहि जयं देहि यशो देहि दिशो जहि शुम्भस्यैव निशुम्भस्य धूर्माक्षस्य च मर्दिनी। रूपं देहि जयं देहि यशो देहि दिशो जहि वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी। रूपं देहि जयं देहि यशो देहि दिशो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी। रूपं देहि जयं देहि यशो देहि दिशो जहि
न तेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि दिशो जहि अस्तु वद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि चण्डिके सततं ये त्वा मर्चयन्तीह भक्तितः रूपं देहि जयं देहि यशो देहि दिशो जहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि दिशो जहि विदेहि द्विषितां नासां विदेहि बलमुच्चकैः रूपं देहि जयं देहि यशो देहि दिशो जहि विदेहि देवि कल्याणं विदेहि परमां श्रियां रूपं देहि जयं देहि यशो देहि दिशो जहि सुरासुरशिरोरत्ना निघ्रेष्टचरणाम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि दिशो जहि प्रचण्डदैत्यदर्पघ्ने चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि दिशो जहि चतुर्भुजे चतुर्वक्त्रा संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि कृष्णेन संस्तुते देवी सस्वद्भक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि हिमाचलसुतानाथ संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि इन्द्राणिपति सद्भावा पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि देवी प्रचण्डदौर्दण्डा दैत्यदर्पविनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि देवी भक्तजनोद्दामा दत्तानन्दोदयेऽम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि पत्नीं मनोरमां देहि मनोवृत्तानुसारिणी तारिणीं दुर्गसंसारा सागरस्य कुलोद्भवाम् इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः स तु सप्तशती संख्या वरमाप्नोति न संपदाम् ॐ इति देव्याः हरिगलाय स्तोत्रं सम्पूर्णम्। अथ कीलकम् ॐ अस्या
श्रीकीलकमन्त्रस्य शिवऋषिः अनुष्टुप्छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थं सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डे उवाच ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे। सर्वमेतत् विजानीयान् मन्त्राणामभिकीलकाम् सोऽपि क्षेममवाप्नोति सततं जाप्य तत्परः। सिद्ध्यमुच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी अस्तोत्रमात्रेण सिद्ध्यति। न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्धेन सर्वमुच्चाटनादिकाम् समग्र्यानपि सिद्ध्यन्ति लोकशङ्कामिमां हरः। कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभाम्। स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकार सः। समाप्तिर्न च पुण्यस्य तां यथावन्नियन्त्रणाम् सोऽपि क्षेममवाप्नोति सर्वमेवं न संशयः। कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति। इत्थं रूपेण कीलेन महादेवेन कीलकां योनिष्कीलां विधायैनां नित्यं जपति संस्फुटां। स्वसिद्धिः स्वगणः सोऽपि गन्धर्वो जायते नरः न चैवाप्यतस्य भयं क्वापीह जायते। नापमृत्युवशं याति मृतो मोक्षमवाप्नुयात्। ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति। ततो ज्ञात्वेव सम्पन्ना मिदं प्रारभ्यते बुधये। सौभाग्यादि च यत् किञ्चिद् दृश्यते ललनाजने तत् सर्वं तत् प्रसादेन तेन जाप्यमिदं शुभाम्। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे समतिरुच्यकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तात। ऐश्वर्यं यत् प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परो मोक्षः सूयते सान किञ्जनैः। ॐ इति देव्याः कीलकस्तोत्रं सम्पूर्णम्। अथ प्रथमोऽध्यायः विनियोगः। ॐ प्रथम चलित्रस्य
ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अगरिस्तत्त्वं ऋग्वेदः स्वरूपम् श्रीमहाकाली प्रीत्यर्थे प्रथम चलित्रपाठे विनियोगः। अथ ध्यानम्। ॐ खड्गं चक्रगदेषु चापपरिघां शूलं भुशुण्डिं शिरः शङ्खं सन्दधतिं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभाम्। ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डे उवाच ॐ सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामये तदुत्पत्तिं विस्तराद्गदतो मम महामायानुभावेन यथा मनमन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोरवेः स्वारोचिषेन्तरे पूर्वां चैत्रवंशसमुद्भवः सूरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् बभूवुः शत्रवो भूपा कोलाविध्वंसिनस्तदा तस्य तैरभवद्युद्धा मते प्रबलदण्डिनः न्यूनेरपि शतैर्युद्धे कोलाविध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागास्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतां तत्रापि स्वपुरे ततः ततो मृगया व्याजेन हृतस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगाम गहनं वनां स्वतत्राश्रममद्राक्षीद् द्विजवर्यस्य मेधसः प्रशान्तस्वापदाकीर्णां मुनिशिष्योपशोभितां तस्थौ कञ्चित्सकालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरांस्तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः मतपूर्वै पालितं पूर्वं मया हीनं पुरं हि तत् मदभृत्यैस्तैरसद्भृत्यैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ति सदा मदः मम्बैरिव संयातः कान् भोगानुपलप्स्यते
ये ममानुगता नित्यां प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहिवृताम् असम्यग्वयशीलस्तै कुर्वद्भिः सततं व्ययाम् सञ्चितः सोऽति दुःखेन क्षयं कोऽसो गमिष्यति एतच्चान्यच्च सततां चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श सः सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र कः सशोक इव कसमात्मां दुर्मना इव लक्ष्यसे इत्याकर्णवचस्तस्य भूपते प्रणयोदितां प्रत्युवाच सतं वैश्यां पश्रयावनतो नृपां वैश्योवाच शमाधिर्नाम वैश्योः मुतपन्नो धनिनां कुले पुत्रदारै निरस्तश्च धनलोभादिसाधुभिः विहीनश्च धनैर्दारै पुत्रैरादाय मेधनां वनमभ्यागतो दुःखे निरस्तश्चाप्तबन्धुभिः सोऽहं न वेम्नि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेमा मच्छेमं किं नु साम्प्रतां कथं ते किं नु सद्वृत्ता दुर्वृत्ताः किं नु मे सुताः राजोवाच जये निरस्तो भवां लुब्धये पुत्रदारादिभिर्धनये तेषु किं भवतः स्नेहान् तेषु किं भवतः स्नेहा मनुबधनाति मानसां वैश्योवाच एवमेतद्यथा प्राह भवान्न समदगतं वचः किं करोमि न बधनाति मम निष्ठुरतां मनः जये सन्त्यज पितृस्नेहां धनलुब्धैर्निराकृतः पते स्वजनहार्दं च हार्दिं त्वेषेव मे मनः किमेतन्नाभिजानामि जानान्नपि महामते जतप्रेमप्रवणं चित्तां विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं जनमनस्ते स्वा प्रीतिषु निष्ठुरां मार्कण्डे उवाच ततस्तौ सहितौ विप्रा तं मुनिसमुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तुतौ यथा न्यायां यथार्हं तेन संविदाम् उपविष्टौ कथां कश्चित् चक्रतुर्वैश्यपार्थिवौ राजौवाच भगवंस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तात
दुःखाय जनमे मनसः स्वचित्ताय ततां विना मम त्वं गजराजस्य राजाङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमः अयं च निकृतः पुत्रैर्दारैर्भृत्यै तथोज्झितः स्वजनेन च सन्त्यक्तास्तेषु हार्दे तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत् किमेतन्महाभाग जनमोह ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषुर्वाच ज्ञानमस्ति समस्तस्य यन्तोर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचित् रात्राबन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृश्य केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजाः सत्यां किन्तु ते न हि केवलाम् यतो हि ज्ञानिनः सर्वे पशुपक्षी मृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्तथोभयो ज्ञानेऽपि सति पश्येतान् पतङ्गाच्छवचंक्षुषुः कनमोक्षान्द्रितान् मोहात् पीड्यमानानपेक्षुधा मानुषा मनुजव्याघ्र साभिलाषाः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममता गर्ते मोहगर्ते निपातिता महामाया प्रभावेन संसारे स्थितकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पते महामाया हरेश्चैखा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसे देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छते तया विसृज्यते विश्वां जगदेच्च चराचरां सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च शैव सर्वेश्वरेश्वरी राजोवाच भगवन् काहि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विजा जतप्रभावा च सा देवी
यत्स्वरूपा यदुद्भुवा तत्सर्वं श्रोतुमिच्छामि तत्तो ब्रह्मविदाम्बरा। ऋषिर्वाच नित्येव सा जगन्मूर्तिस्तया सर्वमितं ततां तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम। देवानां कार्यसिद्ध्यर्थं माविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्यापविधीयते। योगनिद्रां यदा विष्णुर्जगत्येकार्णवे आस्तिर्यं शेषभजता कल्पान्ते भगवान् प्रभु तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ। स्वनाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनां तुष्टावयोगनिद्रां तामेकाग्रहृदयस्थितः विबोधनार्थाय हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवती विष्णो रतुलां तेजसः प्रभः। ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि बखट्कारः स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्राम्मिका स्थिता अर्धमात्रा स्थिता नित्या जानुचार्या विशेषतः। त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयेतद्धारयते विश्वं त्वयेतत्सृज्यते जगत् त्वयेतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा। विशिष्टौ सृष्टिरूपा त्वां स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतेस्त्वं च सर्वस्य गुणत्रया विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रींस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापनी वाना भुसुण्डी परिधायुधा सौम्या सौम्यतरा शेषा सौम्येभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद् वस्तु सद्सद्वाखिलात्मिके
तस्य सर्वस्य जाशक्तिः सा त्वं किं स्तूयते तदा तस्य सर्वस्य जाशक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्त्रष्टा जगत्पात्यतिजो जगात् सोऽपि निद्रावसं नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णुः शरीरग्रहण महमीशान एव च कारितास्ते यतो तस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुता मोहयितो दुराधर्षा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिर्वाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णो प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहु हृदयेभ्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे हि शयना ततः सददृशे च तौ मधुकैटभौ दुरात्माना बतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावन्तुं ब्रह्मानं जनितोद्यमौ समुत्थाय ततस्थाभ्यां युधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुः प्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरोस्मत्तौ ब्रीयतामिति केशवाम् श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वद्याबुभावपि किमन्येन वरेणात्र एतावद्धिवृतं मम ऋषिर्वाच वाञ्छिताभ्यामिति तदा सर्वमापोमयं जगात् विलोक्यताभ्यां गतितो भगवान् कमलेक्षणः आवां जहिनयत्रोर्वि सलिलेन परिप्लुता ऋषिर्वाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या दिव्यास्तु भूयः शृणु वदामि ते ऐङ्गों इति श्रीमार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः। अथ द्वितीयोऽध्यायः विनियोगः।
ॐ मध्यं चलित्रस्य विष्णुर्ऋषिः महालक्ष्मीर्देवता उशनिकछन्दः शाकाम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदः स्वरूपं श्रीमहालक्ष्मी प्रीत्यर्थं मध्यं चलित्रपाठे विनियोगः। अथ ध्यानम्। ॐ अक्षस्त्रकबरशृङ्गदेषु कुलिसां पदमं धनुष्कुण्डिकां दण्डां शक्तिमसिं च चर्मजलजां घण्टां सुराभाजनां शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननां सेवे शैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। ॐ ह्रीं ऋषिर्वाच देवासुरमभुद्बुद्धां पूर्णमब्धशतं पुरा महिषे सुरानामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितां जित्वा च सकलान् देवा निन्द्रो भुन्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रे सगरुडध्वजौ यथा वृत्तं तयोस्तद्वान् महिषासुरचेष्टितां त्रिदशा कथयामासुर्देवाभिभवविस्तरां सूर्येन्द्रागण्यनीलेन्दु यमस्य वरुणस्य च अन्येषां चाधिकाराणां स्वयमेवाधितिष्ठति स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति तथा मर्त्या महिषेन दुरात्मना एतद्वः कथितं सर्वा ममरारि विचेष्टितां शरणं वः प्रपन्नास्मो वधस्तस्य विचिन्यताम्। इत्थं निशम्य देवानां वचांसि मधुसूदनः चकार कोपं शम्भुश्च भ्रुकुटे कुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदना ततः निश्चक्रामहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतः सुमहत्तेजस्तच्चैक्यं समगच्छत अतीव तेजसः कूटां ज्वलन्तमिव पर्वतां द्रादृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तराम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजाम् एकस्थं तदभुन्नारी व्याप्तलोकत्रयं त्विषा जदभुच्छाम्भवं तेजस्तेनाजायन्त जदभुच्छाम्भवं तेजस्तेनाजायत तन्मुखां याम्येन च भवन् केशा
बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवात् वारुणेन च जङ्घोरो नितम्बस्तेजसा भुवः ब्राह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूता प्राजापत्येन तेजसा नयनत्रितयं यज्ञे यथा पावकतेजसा भुवौ च सन्ध्यायोस्तेजः श्रवणावनिलस्य च अन्ये सा चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्य मुदं प्रापुर्मरामहिषार्दिताः शूलं शूलाद्विनिष्कृत्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्यः स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुतासनः मारुतो दत्तवांश्चापां बाणपूर्णे तथे सुधे वज्रमिन्द्रः समुत्पाद्यः कुलिसादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावजाद्गजात् कालदण्डाद्यमोदण्डां पासां चम्बूपतिर्ददौ प्रजापतिश्क्षमां मालां ददौ ब्रह्माकमण्डलूं समस्तरोमकूपेषु निजरास्मिन् दिवाकरः कालश्च दत्तवान् खड्गां तस्याश्चर्म च निर्मलां क्षीरोदश्चामलं हार मजरे च तथाम्बरे चूडामणिं तथा दिव्यां कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रां केयूरान् सर्वबाहुषु नुपुरौ विमलौ ताद्वात् ग्रेवेयकमनोत्तमाम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चातिनिर्मलाम् अस्त्राण्येकरूपाणि तथा भेद्यं च दंसनाम् अम्बलान् पङ्कजां मालां शिरस्यूरसि चापराम् अद्ददज्जलधिस्तस्यै पङ्कजं चातिशोभनाम् हिम्बानवाहनं सिंहां रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितां नागहारं ददौ तस्यै धत्तेजः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चहे
साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृतस्नामापूरितं नभः अमायताति महता प्रतिशब्दो महानभूत् चुक्षुभु सकलालोकाः समुद्राश्च चकम्पिरे चचाल वसुधा चेलुः सकलाश्च मयीधराः जयेति देवाश्च मुदाः तामुचुः सिंहवाहिनीम् तुष्टुवुर्मुनयश्चैनां भक्तिनम्रार्तमूर्तयः दृष्ट्वा समस्तं संक्षुब्धां त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते सन्नद्धाखिलसैन्यास्ते समुतस्थोरुदायुधाः आकिमेतद्यते क्रोधा दाभास्य महिषासुरः अभ्यधावत तं सवदा मशेषैरसुरैर्वितः सददर्श ततो देवीं व्याप्तलोकत्रयां त्विषा पदाक्रान्त्या नटभूमां क्रीटोलीलिखिताम्बरां क्षोभिता शेषपातालां धनुर्जानिः स्वनेन तां दिशो भुजसहस्रेण समन्ताद्व्याप्तसंस्थितां ततः प्रववृते युद्धां तया देव्या सुरद्विषां शास्त्रास्तैर्बहुधा मुक्तैर्रादीपीतदिगन्तरां महिषासुरसेनानीश्चिक्षुराख्यो महासुरः यूधे चामरश्चान्ये चतुरङ्गबलान्वितः रथानामयुतैः षड्भिरुद्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः पञ्चाशद्भिश्चान्युतैरसिलोमा महासुरः अयुतानां शतैः सर्गभिर्बाष्कलो युधेरनये गजबाजिसहस्रोघैरनैकैः परिवारितः वृतो रथानां कोट्यां च युद्धे तस्मिन् युध्यत बिडालाख्यो युतानां च पञ्चाशदभिरतायुतैः युधे संयुगे तत्र रथानां परिवारितः अन्ये च ततरायुतसो रथनागहयैर्वृताः युधो संयुगे देव्या स्वतत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्र भुन्महिषासुरः तोमरैर्भिण्डिपालैश्च शक्तिभिर्मुसलैस्तथा योधो संयुगे देव्या खड्गये परशुपट्टिशये केचिच्चिक्षपुः शक्तिः केचित् पाशांस्तथा परे देवीं खड्गपहारेस्तु ते तां हन्तुं प्रचक्रमुः शापि देवी ततस्तानि
शास्त्रन्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशास्त्रार्थवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शास्त्रन्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो धुटसतो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विबहुतासनः निःश्वासनमुमचेयांश्च युद्धमानारण्यम्बिका त एव सद्यः सम्भूता गणा शतसहस्रशः योधुस्ते परशुभिर्भिण्डिपालासिपत्तिशये नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिताः अवादयन्तः पटहाना गणाशङ्खास्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमहासुरान् पातयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यान् कर्षयात् केचिद्विधा कृतास्तीक्ष्णये खड्गपातैस्तथा परे विपोथितानि पातेन गदया भुवि सेरते वेमुश्च केचिद्रुधिरां मुसलेन भृसंहताः केचिन्निपतिता भूमौ भिन्नाशूलेन वक्षसे निरन्तरासरौघेन कृता केचिद्रणाजिरे शेनानुकारिणः प्राणान् मुमुचुस्त्रे दशार्दनाः केषाञ्चित् बाहवश्छिन्ना छिन्नग्रीवास्तथा परे शिरांसे पेतुरन्येषा मन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यामहासुराः एकबाहवक्षिचरणाः केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धायुधुर्देव्याः गृहीतपरमायुधा न नितुश्चापरे तत्र युद्धे तूर्जलयाश्रिताः कबन्धा छिन्नशिरसः खड्गशक्त्युष्टिपाणयः तिष्ठ तिष्ठेति भासन्तो देवी मन्ये महासुरः पातितैरथनागास्वैर्सुरैश्च वसुन्धराः अगम्या सम्भवत्तत्र यत्राभूत्समहारणः शोणितोद्यामहानद्यः सद्यस्तत्र प्रतुष्टुभुः मध्ये चासुरसैन्यस्य वराणासुरवाजिनां क्षणेन तन्महासैन्या मसुराणां तथाम्बिका निन्नेक्षयं यथा वहनेस्त्रिणदारुणमहाचयाम् स च सिंहो महानाद
मुत्सृज्यन्धुतकेसरः शरीरेभ्यो मरारीना मसूनिव विचिन्वति शरीरेभ्यो मरारीना मसूनिव विचिन्वति देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैषां तुष्टुसुरदेवा पुष्पवृष्टिमुमोच देव। ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मनवन्तरे देवी महात्म्ये महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः। अथ तृतीयोऽध्यायः। अथ ध्यानम्। ॐ उद्यद्भानुसहस्रिकान्तिमरुणा क्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरां हस्ताब्जैर्दधतीं त्रिनेतविलसाद् वक्त्रारविन्दस्त्रियां देवी बद्धहिमांशुरत्नमुकुटां वन्दे रविन्दस्थिताम्। ॐ ऋषुर्वाच निहन्यमानं ततसैन्यमवलोक्य महासुरः सेनानिश्चिक्षुरः कोपाद्ययो योद्धुमथाम्बिकां स्वदेवीं सरभरसेनां बबर्ष समरे सुरः यथा मेरुगिरे शृङ्गे यथा मेरुगिरे शृङ्गां तोयभरसेन तोदयः तस्यश्चित्वा ततो देवी लीलयैव सरोत्करान् जघान तुरगान् बाणैर्यन्तारं चैव वाजिनां चिच्छेदा च धनुः सद्यो ध्वजं चातिसमुच्छितां बिव्याध चैव गात्रेषु छिन्नधन्वानमासुगैः सचिन्नधन्वा विरथो हतास्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि अजगामभुजे सव्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य पफालनिपनन्दना ततो जग्राह शूलं सा कोपादारुणलोचनः चिच्छेव च ततस्तस्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिः रविबिम्बमिमाम्बरात् दृष्ट्वा तदावतच्छूलां देवी शूलममुञ्चत तच्छूलं सतधातेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य चमूपतौ आजगाम गजारूढश्चामरस्त्रिदशार्दनः सोऽपि शक्तिं मुमोचाथ देव्यास्तामम्बिका द्रुताम् हुङ्काराभिहतां भूमौ पातयामास निष्प्रभां भगनां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलां बाणैस्तदपि सच्छिनात्
ततः सिंहः समुत्पत्त्यः गजकुम्भान्तरे स्थितः बाहुयुद्धेन युधे तेनोचैस्त्रिदशारिणा युद्धमानौ ततस्तौ तो तस्मान्नागान् महिङ्गतौ युधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात्खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृताम् उदग्रश्चरणे देव्या शीलाभिक्षार्दिभिर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामास चोद्धताम् बाष्कलं बिण्डिपालेन बाणैस्ताम्रां तथान्धकाम् उग्रास्यमुग्रवीर्यं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जगान परमेश्वरी बिडालस्यासिनाकायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरैर्निन्नेयमक्षयाम् एवं संक्षीयमानेतो स्वसैन्यमहिषासुरः माहिषेना स्वरूपेण त्रासयामास तान् गणान् कांक्षेष्टुण्डप्रहारेण खुरक्षेपैस्तथा परान् लाङ्गूलटान्दितांश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन काञ्चिदपरा नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रथमानीकमभ्यधावत सोऽसुरः सिंहं हन्तुं महादेव्या कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः खुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुच्चां चिच्छेव च ननाद च वेगभ्रमणविच्छुन्ना महीतस्य व्यसिर्यत लाङ्गूलेनाहतश्चाब्धिः प्लावयामास सर्वतः घृतसिंहविभिन्नाश्च खण्डं खण्डं ययुर्धनाः श्वासानिलास्ताः सतसो निपेतुर्भनभसोचलाः इति क्रोधसमाधमात मापतन्तं महासुरां दृष्ट्वा सा चण्डिका कोपां तद्वधाय तदाकरोत् सा छित्त्वा तस्य वैपासां तं बबन्ध महासुरां तत्याजमहिषं रूपां सोऽपि बद्धो महामृधे ततः सिंहो भवत्सद्यो यावत्तस्याम्बिका शिरः छिन्नति तावत् पुरुषः खड्गपाणिरदृश्यत तत एवासु पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहां तं चकर्ष जगर्ष च करशस्तु करं देवी खड्गेन निरकृन्तत ततो महासुरो भूयो
माहितं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरां। ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमां पपौ पुनः पुनश्चैव जहासारुणलोचना। ननर्दः चासुरः शोऽपि बलवीर्यमदोद्धतः निशानाभ्यां च चिक्षेप चण्डिका प्रतिभूधरान्। सा च तान् प्रहीतांस्तेन चूर्णयन्ति सरोत्करैः। उवाच तं मदोद्धूता मुखरागाकुलाक्षरां। देव्यौवाच गर्ज गर्ज छनं मूढा मधुयावदपि पिबाम्यहं। मया त्वयि हतैस्त्रैव गर्जिष्यन्त्याशु देवताः। ऋषिर्वाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरां। पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत्। ततः सोऽपि पदाक्रान्तस्तया निजमुखात् ततः। अर्धनिष्क्रान्त एवासीद् देव्या वीर्येण संवृतः। अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः। तया महासिना देव्या शिरश्छित्त्वा निपातितः। ततो हाहाकृतं शर्मां दैत्यसैन्यं ननासतात्। प्रहर्षं च परं जगमुः सकला देवतागणाः। तुष्टुवुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः। जगुर्गन्धर्वपतयोः न नृतुश्चाप्सरो गणाः। ॐ इति मार्कण्डे पुराणे सावर्णिके मनवन्तरे देवी महात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः। अथ चतुर्थोऽध्यायः ध्यानम्। ॐ कालाभ्रामाङ्कटाक्षैरभिकुलभयदां मौलिबद्धेन्दुरेखां। शङ्खं चक्रं कृपानं त्रिशिखमपि करे रुद्वहन्तीं त्रिनेत्रां। सिंहस्कन्धाधिरूढां त्रिभुवनमखिलां तेजसा पूरयन्तीं। ध्यायेद्दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामही। ॐ ऋषिर्वाच सक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या। तां तुष्टवुः प्रणतिनम्रशिरोधरां सा। बाग्भे प्रहर्षपुलकोद्गमचारुदेहा। देव्या यया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या। तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नतास्म विदधातु शुभानि सानः। यस्याः प्रभावमतुलं भगवाननान्तो ब्रह्महरश्च नहि वक्तुमलं बलं च। सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु। या श्रीः स्वयं सुकृतिनां भवने स्वलक्ष्मी
पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां नतास्म परिपालय देवि विश्वाम् किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिबीर्यमसुराक्षयकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिराप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवै पितृगणस्य च तृप्तिहेतु रुच्यार्जसे त्वमत एव जनैः स्वधा च जामुक्तिहेतुरविचिन्त्य महाव्रता त्वमभ्यास्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरास्तसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुविमलर्गजुषां निधाना मुद्गेथराम्यपदपाठवतां च शाम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीकैटभारिहृदयैककृताधिवासा गौरी त्वमेव ससि मौलिकृता प्रतिष्ठा ईतत्सहासममलं परिपूर्णचान्द्र बिम्बानुकारि कनकोत्तमकान्तिकान्ताम् अत्यद्भुतं प्रहितमातरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रुकुटिकरालं मुद्यच्छशाङ्कसदृशच्छविजान्न सद्यः प्राणान् मुमोच महिषास्तदतीव चित्रम् कैर्जीव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यतस्त्वमेता नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्त एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना धर्म्यानि देवि सकलानि सदैव कर्म
न्यात्यादृतः प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च ततो भवति प्रसादा लोकत्रयेऽपि फलदाननुदेवितेन दुर्गे स्मृता हरसि भीतिमशेषजान्तो स्वस्ति स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता एभिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापम् सङ्ग्राममृत्युमधिगाम्य दिवां प्रयान्तु मत्वेति नूनमहितान् विनिहांसि देवी दृष्ट्वैव किं न भवति प्रकरोति भाष्मम् सर्वासुरा नरिसुजात्प्रहिनोषि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपि शास्त्रपूता इत्थं मतेर्भवति ते स्वपितेति साध्वे खड्गप्रभानिकरविस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन दिशो सुराणाम् यन्नागता विलयमांसुमदेन्दुखाण्ड योग्यानां तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्ये वीर्यं च हान्तिहृतदेव पराक्रमाणाम् वैरेष्वपि प्रकटितैव दया त्वयित्थं केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारिकुत्र चित्ते कृपा समरनिष्ठुरता च दृष्ट्वा त्वज्जेव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणा भयमाप्यपास्त मस्माकमुन्मदसुरारिभवं नमस्ते शूलेन पाहि नो देवे पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्ञानिः स्वनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी सौम्यानि जानि रूपाणि त्रैलोक्ये विचरन्ति ते जानि चात्यर्थघोराणि तैरसमान् रक्ष शर्वतः ऋषिरुवाच एवं स्तुदासुरैर्दिव्यैर्कुसुमैर्नन्दनोद्भवैः अर्चितां जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसाद सुमुखे समस्तान् प्रणतान् सुरान् दिव्योवाच
व्रियतां त्रिदशाः सर्वे यतसमत्तो विवाञ्छितं देवाऊचुः भगवत्या कृतं शर्वां न किञ्चिदवशिष्यते यदयं नियतः सतरो रसमाकं महिषासुरः यदि चापि वरो देयास्तयास्माकं महेश्वरी संस्मृता त्वन्नो हिंसेथा परमापदः यश्च मर्त्यस्तवैरेभिस्त्वां तोष्यत्यमलानने तस्य वित्तरति विविधैर्धनदारादिसम्पदां वृद्धये स्मत्प्रसन्ना त्वां भवेथा सर्वदाम्बिके। ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृपा। इत्येतत् कथितं भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी। पुनश्च गौरीदेहात् सा समुद्भूता यथा भवत् बधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी। तस्सृणुष्व मया ख्यातं यथावत् कथयामि ते। ह्रीङ्गोम इति मार्कण्डे पुराणे शावर्णिके मनवन्तरे देवी महात्म्ये शक्रादिस्तुतिर्नाम चतुर्थोऽध्यायः। अथ पञ्चमोऽध्यायः विनियोगः। ओमस्य श्री उत्तरचलित्रस्य रुद्रऋषेः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भाराम्बरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपां श्रीमहासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। अथ ध्यानम्। ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकां हस्ताब्जैर्दधतिं धनान्तविलसात् क्षीतां सुतुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगता माधारभूतां महा पूर्वामात्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम्। ॐ क्लीं ह्रीसुर्वाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां सचीपते त्रैलोक्ययज्ञभागश्च ऋतामदबलाश्रयात् तावेव सूर्यतां तद्वात् धिकारं तथैन्दवां कौबेरमथयाम्यं च चक्राते वरुणस्य च तावेव पवनर्धिं च चक्रतुर्वहनिकर्म च ततो देवविनिर्धूता भ्रष्टराज्या पराजिता ऋताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजितां तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः
भवतां नाशयिष्यामि तच्छमात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरां जगमुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः देवाऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकीर्त्यै भद्रायै नियताः प्रणताश्मतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कुरमो नमो नमः नैऋत्यै भूभृतां लक्ष्म्यै शरवाण्येते नमो नमः दुर्गायै दुर्गपालायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूर्मायै सततं नमः ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति सवदिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु
शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः चितिरूपेण या कृष्णा मेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः अस्तुतासुरैर्पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः जासाम्प्रतं चोद्धतदैत्यतापितैः रसमाभिरीसा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः शर्वापदो भक्तिविनाम्रमूर्तिभिः ऋषिर्वाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययौ तो ये जाह्नव्यानि पनन्दना सा ब्रवीतान् सुरान् शुभ्रोर्भवद्वेस्तु यतेऽत्र काः शरीरकोशतश्चास्याः समुद्भूता ब्रवीच्छिवा स्तोत्रं ममैतद् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेते समरे निशुम्भेन पराजितः देवैः समेतैः समरे
निशुम्भेन पराजितैः शरीरकोशाद्यत्तस्या पर्वत्या निःसृताम्बिका कौसकेति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपां बिभ्राणांशु मनोहरां ददर्श चन्दो मुण्डश्च भृत्यो शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यस्ते स्त्रीमहाराज भासयन्ति हिमाचलां नैव तादृक् क्वचिद्रूपां दृष्टं केनचिदुत्तमां ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वरा स्त्रीरत्नमतिचारवङ्गी द्योतयन्ती द्विषस्त्विषा सा तु तिष्ठति दैत्येन्द्र तां भवान् दंष्टुमर्हति यानि रत्नानि मनयो गजास्वादिनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भ्रान्ति मे गृहे ऐरावतः समानीतो ग्रजरत्नं पुरन्दरात् पारिजातश्चरुश्चायां तथैवोच्चैः स्रवाहयः विमानं हंससंयुक्ता नेततिष्ठति तेङ्गणे रत्नभूतमिहानीतां यदासीद्वेधसोद्भुतां निधिरे सह महापद्मः समानीतो धनेश्वरात् किञ्जलेनिं ददौ चाब्धेर्मालामम्बनपङ्कजां छत्रं ते वरुणङ्गेः काञ्चनस्त्रावितिष्ठते तदायं स्यनन्दनवरो जहपुरासीत् प्रजापते मृत्योरुत्क्रान्तिदानामा शक्तिरीशः त्वया हृता पाशः सलीलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजातश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यां मग्निशौचे च वाससि एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कसमान गृह्यते ऋषिर्वाच निशम्येति वचः शुम्भः स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवां दूतं देव्या महासुराम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैल्यो देशेति शोभने सा देवी तां ततः प्राह सलक्ष्मणं मधुरया गिरा दूतवाच देवी दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताज्ञः सर्वासु यः तदा देवयोनिषु निर्जिताखिलदैत्यारेः स यदाह शृणुष्वतात्
मम त्रैलोक्यमखिलां मम देववसानुगाः यज्ञभागानहं सर्वानुपास्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वस्यान् शेषतः तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनां क्षीरोदमथनोद्भूता मस्वरत्नं ममामरैः उच्चैस्रवसंज्ञां तत्प्रणिपत्य समर्पिताम् यानि चान्यानि देवेषु गन्धर्वेषु रनेषु च रत्नभूतानि भूतानि तानि मज्येव शोभने स्त्रीरत्नभूता त्वां देवी लोके मन्यामहे वयं सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयं मां वा ममानुजं वापि निशुम्भमुरुविक्रमां भजत्वं चञ्चलापाङ्गे रत्नभूता शिवय्यतः परमेश्वर्यमतुलां प्राप्स्यते मतपरिग्रहात् एतद्बुद्ध्या समालोच्य मतपरिग्रहतां भज ऋषिर्वाच इत्युक्ता सा तदा देवी गम्भीरान्तस्थिता जगौ दुर्गा भगवती भद्रा ययेदं धार्यते जगत् देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चिदयोदितां त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किं त्वत्र यत् प्रतिज्ञातां मिथ्या तत् क्रियते कथां श्रूयतामल्पबुद्धिस्त्वात् प्रतिज्ञा जाकृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके सौमे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु दूतोवाच अवलिप्तासि मैवं त्वां देवि ब्रूहि ममाग्रतः त्रैलोक्ये कः पुमां तिष्ठे दग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवानवयुधि तिष्ठन्ति सम्मुखे देवी किं पुनस्ति त्वमेकिका इन्द्राद्या सकला देवास्तस्थुर्येषां न संयुगे शुम्भादीनां कथं तेषां स्त्रीपयास्यसि सम्मुखां सा त्वं गच्छ मयो भोक्ता पार्श्वं शुम्भनिशुम्भयो केशाकर्षणनिर्धूता गौरवामागमिष्यसि देव्योवाच एवमेतद्बले शुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा स्वत्वमगच्छ मयोक्तं ते यदेतत् सर्वमादृतः तदा चक्ष्वासुरेन्द्राय स च युक्तं करोतु तत् ॐ इति मार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये देव्या दूतसंवादो नाम 5मोऽध्यायः।
अथ षष्ठोऽध्यायः ध्यानम्। ॐ नागाधीश्वरविस्तरां फणिफणो तं शोरुरत्नावली भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासितां मालाकुम्भकपालनीरजकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वरभैरवाङ्कनिलयां पदमावतीं चिन्तयेत्। ॐ ऋषिरुवाच इत्याकर्णवचो देव्याः स्वधूतोमर्षपूरितः समाचष्टं समागम्य दैत्यराजाय विस्तराद्। तस्य दूतस्य तद्वाक्यं माकर्ण्यासुरराट्ततः सक्रोधः प्राह दैत्यानाम् इत्याकर्णवचो देव्या स्वदूतोमर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तराद्। तस्य दूतस्य तद्वाक्यं माकर्ण्यासुरराट्ततः सक्रोधः प्राह दैत्यानाम् मधिपं धूर्मलोचनां हे धूर्मलोचनाशो त्वां स्वसैन्यपरिवारितः तमानय बलाद्दुष्टां केशान् करसनविह्वलां तत्र परित्राणदः कश्चित् यदि तिष्ठते परः सहन्तव्यो मरो वापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूर्मलोचनः वृतः षष्ट्या सहस्राणां मसुराणां द्रुतं ययौ स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगादोच्चै प्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत् प्रीत्याद्यः भवति मदभरतारमुपश्यति ततो बलान्नयामि सा केशाकर्षणविह्वलां। देव्यौ उवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नायसि मामेवां ततः किं ते करोम्यहम्। ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्ता मसुरो धूर्मलोचनः हुङ्कारेणैव तं भस्म सा चकाराम्बिका ततः अत क्रुद्धं महासैन्य मसुराणां तथाम्बिका बवर्ष सायकैस्तीक्ष्णैस्तथा शक्ति परस्वधये ततो ढुटसतः कोपात् कृत्वा नादं शुभैरवां पपातासुरसेनायां सिंहो देव्या स्ववाहनः काञ्चित् करप्रहारेण दैत्यानाशेन चापरान् आक्रम्य चाधरेणान्यान् स्वजघानमहासुरान् केषाञ्चित् पाटयामास नखैकोष्ठानि केसरे तथा तलप्रहारेण शिरांसे कृतवान् पृथक् विच्छिन्नबाहुशिरसः कृतास्तेन तथा परे
पपौ च रुधिरं कोष्ठा दन्येषां धुतकेसरा क्षणेन तदबलं शर्वां क्षयं नीतं महात्मना तेन केसरिना देव्या वाहनेनातिकोपिना श्रुत्वा तं शूरं देव्या निहितं धुर्मलोचनां बलं च क्षयितं कृष्णां देवी केसरिना ततः चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च शासमानियतां लघु केशे स्वाकृष्य बद्ध्वा वा यदीवः संशयो युधे तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम् ॐ इति मार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शुम्भनिशुम्भसेनानी धूर्मलोचनवधो नाम षष्ठोऽध्यायः। अथ सप्तमोऽध्यायः ध्यानम्। ॐ ध्यायेयं रत्नपीठे सुककलपठितं शृण्वन्तीं श्यामलाङ्गीं न्यास्त्यैकाङ्घ्रीं सरोजे शशिकलधरां वल्लकीं वादयन्तीं कहलाराबद्धमालां नियमित बिलसच्चोलिकां रक्तवस्त्रां माताङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासिभालाम्। ॐ ऋषिरुवाच आज्ञाप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता ययोरभ्युद्यतायुधाः ददृशुस्ते ततो देवी मीषद्धासां व्यवस्थितां सिंहस्योपरि शैलेन्द्र शृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातो मुद्यमं चक्रुरुद्यताः आकृष्टचापासिधरास्तथान्ये तत्समीपगाः ततः कोपं चकारोच्चये रम्बिका तानरीन् प्रति कोपेन चास्या वदनां मसीवर्णमभुत्तदा भ्रुकुटे कुटिला तस्या ललाटपलकाद्रुतां कालीकरालवदना विनिष्क्रान्ता शिपाशिनी विचित्रखरवाङ्गधरा नरमाला विभूषणा द्वीपी चर्मपरिधाना शुष्कमांसातिभैरवा अतिविस्तारवदना जिह्वा ललनभीषणा निमग्ना रक्तनयना नादापूरितदिङ्मुखा सा वेगेनाभिपतिता घातयन्ति महासुरान्
सैन्ये तत्र सुरारीणा मा भक्षयत तदबलाम् पार्श्वनिग्रहाङ्कुशग्राहे योधघण्टाशमन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योद्धमतुर्गये रथं सारथिना सह निक्षिप्य वक्त्रैर्दशनैश्चर्वयन्त्यतिभैरवाम् एकं जग्राह केशेषु ग्रीवायामथ चापराम् पादेनाक्रम्य चैवान्या मुरसान्यमपोत्थयात् तैर्मुक्तानि च शास्त्राणि महास्त्राणि तथासुरैः मुखेन जग्राहरुषा दशनैर्मथितान्यपि बलीनां तदबलं शर्वा मसुराणां दुरात्मनां ममर्दा भक्षयच्चान्यान् न्यांश्चाताडयत्तथा हसीना निहता केचित् खड्वाङ्गटाडिताः जगमुर्विनाशमसुरा दन्ताग्राभिहतास्तथा क्षणेन तदबलं शर्वा मसुराणां निपातितां दृष्ट्वा चण्डोऽभिदुद्राव तां कालीमतिभीषणां सर्वरसैर्महाभीमये भीमाक्षीं तां महासुरः छादयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विस्मनानि च तन्मुखां बभूर्यथार्कबिम्बानि सुबहूनि धनोदरां ततो जहासतीरुषा भीमं भैरववादिने काली करालवक्त्रान्तर्दुर्दर्शदशनोज्ज्वला उत्थाय च महासिंहां देवी चण्डमधावता गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिनात् अथ मुण्डोऽभ्यधावत्तां दृष्ट्वा चण्डं निपातितां तामप्यपातयद् भूमौ सा खड्गाभिहतं वृषा हतशेषं ततः सैन्यां दृष्ट्वा चण्डं निपातितां मुण्डं च सुमहावीर्यां दिशो भेजे भयातुरां शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राहः प्रचण्डाट्टहासा मिश्रमभ्येत्य चण्डिकां मया तवात्रो प्रहितौ चण्डमुण्डौ महापशो युद्धयज्ञे स्वयं शुम्भां निशुम्भं च हनिष्यसे ऋषिर्वाच तवानीतौ ततो दृष्ट्वा चण्डमुण्डो महासुरौ उवाच कालीं कल्याणी ललितं चण्डिकावचः यशमाचण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यति। ॐ इति मार्कण्डे पुराणे शावर्णिके मनवन्तरे देवी महात्म्ये
चण्डमुण्डवधो नाम सप्तमोऽध्यायः। अथ अष्टमोऽध्यायः। ध्यानम्। ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अनिमादिभिरावृतां मयूखये रहमित्येव विभावये भवानीम्। ॐ ऋषिर्वाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयिते स्वसुरेश्वरः। ततः कोपपराधीना चेताशुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः। अद्य सर्वबलैर्दैत्याः सरसीतिरुदायुधाः कम्बूनां चतुरशीतिर्निर्यान्तु स्वबलैर्वृता कोटिवीर्चानि 50 सुरानाम कुलानि वै 100 कुलानि धौर्माणां निर्गच्छन्तु ममाज्ञया। कालकादौहृता मौर्या कालकेयास्तथा सुराः युद्धाय सज्जा निर्यान्तो आज्ञया त्वरिता मम। इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्या सहस्रैर्बहुभिर्वृतः। आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणाम् ज्यास्वनैः पूरयामास धरणी गगनान्तराम्। ततः सिंहो महानादा मतीव कृतवान् नृपा घण्टाश्वनेन तन्नादा मम्बिका चोपबृंहयात्। धनुर्जा सिंहघण्टानां नादापूरितदिङ्मुखा निनादैर्भीषणैः काली जिगने विस्तारितानना। तं निनादमुपश्रुत्य दैत्यसैन्यश्चतुर्दिशां देवी सिंहस्तथा काली सरोषये परिवारिताः। एतस्मिन्नन्तरे भूपा विनाशाय सुरद्विषां भवायामरसिंहानां मतिवीर्यबलान्विताः। ब्रह्मेश गुहविष्णूनां तदेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः। यस्य देवस्य तद्रूपां यथा भूषणवाहनां तद्वदेव हि तच्छक्ते रसुरान् योद्धुमाययौ। हंसयोक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणि सा विधीयते। माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहीबलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना।
योद्धुमव्याययौ दैत्या नम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिताः शङ्खचक्रगदा साङ्गा खड्गहस्ताभ्युपाययौ जज्ञवाराहमतुलां रूपं जाबिभ्रतो हरे शक्तिसाप्याययौ तत्र वाराहिं बिभ्रति तनुं नारसिंहे नृसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र सटाक्षेपा क्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैवेन्द्रे गजराजोपरि स्थिताः प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतास्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुराः शीघ्रां मम प्रीत्याह चण्डिकां ततो देवी शरीरात्तो विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा सतनिनादिनी सा चाधुर्मजटिला मीशानमपराजिता दूतत्वं गच्छ भगवान् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावतिगर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयात पातालां यदि जीवितुमिच्छथ बलाबले पादथ चेद् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मच्छिवाः पीसितेन वः यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूतेति लोकेऽस्मिन् ततः साख्यातिमागता तेऽपि श्रुत्वा वचो देव्या शर्वाख्यातं महासुरा अमरसा पूरिता जगमुर् यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे सरशक्त्युष्टिवृष्टिभिः बबरसा रुद्धतामरसास् तां देवीममरारयः सा च तान् प्रहीतान् वाञ्छूलशक्तिपरस्वधान् चिच्छेद्लीलयाधमाता धनुर्मुक्तैर्महेशुभिः तस्याग्रतस्तथा काले शूलपातविदारितान् खड्वाङ्गपोथितांश्चारीन् कुर्वन्ति व्यचरत्तथा कमण्डलो जलाक्षेप हतवीर्यान् हतौजसः ब्रह्माणि चाकरोच्छत्रून् जेन जेनश्मधावते माहेश्वरी त्रिशूलेन यथा चक्रेण वैष्णवे दैत्या जघान कौमारी तथा शक्त्यातिकोपना ऐन्द्रे कुलिसपातेन
सतसो दैत्यदानवाः पेतुर्विदारिताः पृथिव्यां रुधिरौघप्रवर्षिणे तुण्डप्रहारविध्वंस्ता दंष्ट्रा गच्छत वक्षसः बाणामूर्त्यान्यपतांश्चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्ति महासुरान् नारसिंहे च चाराजौ नादापूर्णदिगम्बरा चण्डाट्टहासैरसुराः शिवदूत्यविदूषिताः पीतुः पृथिव्यां पतितांस् तांश्चखादाथ सा तदा इति मातृगणं क्रुद्धां मर्दयन्तं महासुरान् दृष्ट्वाभिपाययैर्विविधैर्नेसुरदेवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमव्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः यूथे सागदापानि रीन्द्रशक्त्या महासुरः ततश्चैन्द्रे स्ववज्रेण रक्तबीजमताडयात् कुलिसेनाहतस्यासु बहुशुश्रावशोणितां समुतस्थुस्ततो योद्धास् तद्रूपास्तत्पराक्रमाः जावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चाप्युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्र शस्त्रपातातिभीषणां पुनश्च वज्रपातेन क्षतमस्य शिरो यदा बबाह रक्तं पुरुषात् ततो जाता सहस्रशः वैष्णवी समरे चैनां चक्रेणाभिजगानः गदया ताडयामास ऐन्द्रे तमशुरेश्वरां वैष्णवी चक्रभिन्नस्य रुधिरस्त्रावशम्भवे सहस्रशो जगद्व्याप्तां तत्प्रमाणैर्महासुरैः सत्या जघान कौमारी वाराही च तथाशिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरां शौचापि गदया दैत्यः सर्वा एवाहनत् पृथक् मात्रेः कोपसमाविष्टो रक्तबीजो महासुरः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवे पपातयो वै रक्तो घस तेना सांच्छतसोऽसुराः तैश्चासुराश्रिकशम्भूतये रसुरैः सकलं जगात् व्याप्तमासि ततो देवा
भयमा जगमुरुत्तमां तान् विशनान् सुरान् दृष्ट्वा चण्डिकाः प्राह सत्वराः उवाच कालीं चामुण्डे वेष्टिर्नं वदनं कुरु मच्छस्त्रपातान् सम्भूतान् रक्तबिन्दुर्महासुरान् रक्तबिन्दो प्रतिच्छत्वां वक्त्रेणानेन वेगिना भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यते भक्ष्यमानास्त्वया चोग्राः न चोत्पश्यन्ति चापरे इत्युक्ता तां ततो देवी शूलेनाभिजगानतां मुखेन कालिजगृहे रक्तबीजस्य शोणितां ततो सा वाजगानाथ गदया तत्र चण्डिकां न चास्यावेदनां चक्रे गदापातोल्पिकामपि तस्याः तस्य देहातो बहुशुस्रावशोणितां यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतिच्छते मुखेन समुद्गता येस्या रक्तपातान् महासुराः तां चखादाथ चामुण्डा पपौ तस्य च शोणितां देवी शूलेन वज्रेण बाणैरसिभिरिष्टिभिः जघान रक्तबीजं तां चामुण्डा पीतशोणितां स्वपपातमहि पृष्ठे शस्त्रसङ्घसमाहतः निरक्तश्च महीपाला रक्तबीजो महासुरः ततस्ते हर्षमतुला मवापुस्त्रिदशा नृपा तेषां मातृगणो जाता ननर्दा सिंहमदोद्धतः। ॐ श्री मार्कण्डे पुराणे शावर्णिके मन्वन्तरे देवी महात्म्ये रक्तबीजवधो नामष्टमोऽध्यायः। अथ नवमोऽध्यायः। ध्यानम्। ॐ बन्दुककाञ्चननिभं रुचिरक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दुसकलाभरणं त्रिनेत्रा मरधाम्बिके समनिशं वपुराश्रयामि। ॐ राजोवाच विचित्रमिदमाख्यातां भगवान् भवता मम देव्याश्चरितमाहात्म्यां रक्तबीजवधाश्रितां भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते। चकार शुम्भो यतकर्म निशुम्भं चातिकोपनः। ऋषिरुवाच चकार कोपमतुलां रक्तबीजे निपातिते। शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानं महासेन्यां विलोक्यामर्षमुद्वहान् अभ्यधावन्निशुम्भोता
मुख्यया शूरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्टपुटाः क्रुद्धाः हन्तुं देवीमुपाययोः आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः हन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः ततो युद्धमतीवासी देव्या शुम्भनिशुम्भयोः सर्वर्षमतीवोग्राम मेघयोरिव वर्षतोः चिच्छेदास्तांश्छणांस्ताभ्यां चण्डिका स्वसरोत्करैः ताडयामास चाङ्गेषु शस्त्रोघैरसुरेश्वरौ निशुम्भो निशितं खड्गां चर्मचादाय शुप्रभाम् अताडयन मूर्धनिं सिंहां देव्या वाहनमुत्तमां ताडिते वाहने देवे शूरप्रेणासिमुत्तमां निशुम्भस्यासु चिच्छेदा चर्मचाप्याष्टचन्द्रकां छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः ताम्यप्यस्य द्विधा चक्रेणाभिमुखागतां कोपाधमाथो निशुम्भोता शूलं जग्राह दानवः आयन्तं मुष्टिपातेन देवी तच्चाप्यचूर्णयात् आबिव्याधगदां शोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशुहस्तं तमायान्तं दैत्यपुङ्गवाम् आहत्य देवी बाणोघैरोपातयत भूतले तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकाम् स्वरथस्तथात्युच्चैर्गृहीत परमायुधै भुजैरष्टाभिरतुरैर्व्याप्याशेषं बभौ नभः तमायान्तं समालोक्य देवी शङ्खमवादयात् ज्याशवदं चापि धनुषा चकारातीव दुस्सहां पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोबलविधायिनां ततः सिंहो महानादा ऐस्त्याभितेह महापदये ततः सिंहो महानादैस्त्याजितेभ महामदये पूरयामास गगनं गां तथैव दिशो दशः ततः काली समुत्पत्त्या गगनं क्षमताडयात् कराभ्यां तन्निनादेन प्राक्त्वनास्तेति तोहिताः अट्टाटहास समशिवां शिवदूती चकारः
तैः शुम्भः कोपं परं ययौ दुरात्मतिष्ठतिष्ठेति व्यजहाराम्बिका यदा तदा जयेत्यभिहितमा देवैराकाशसंस्थितये शुम्भेनागत्य जासक्तेर्मुक्ता ज्वालातिभीषणा आयान्तिं वह्निकूटाभा सा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरां निर्घातनिश्वनो घोरो जितवान् वनीपते शुम्भमुक्ताञ्छरान् देवे शुम्भस्तत्प्रहितांश्चरान् चिच्छेद श्वासदैरुग्रैर्शतशोऽथ सहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजगानताम् स्वतदाभिहतो भूमौ मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामातकार्मुकः आजगान शरैर्देवीं कालीकेशरिणं तथा पुनश्च कृत्वा बाहूना मयुतमदनुजेश्वरः चक्रायुधेन दितिजस छादयामास चण्डिकाम् ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेदतानि चक्राणि स्वशरैसायकांसतान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वैहन्तोम दैत्यसैन्याशमावृतः तस्यापतत एवासो गदां चिक्षेप चण्डिकां खड्गेन शीतधारेण स च शूलं शमाददे शूलहस्तं शमायान्तां निशुम्भममरार्दनां हृदि विव्याधशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयानिशितोपरः महाबलो महावीर्यास्तिष्ठेति पुरशो वदान् तस्य निष्क्रामतो देवी प्रहस्य स्वनवत्ततः शिरश्चिच्छेद खड्गेन ततो सावपतद्भुवे तथा सिंहश्च खादोग्र दंष्ट्राक्षुणशिरोधरान् असुरांस्तांस्तथा काले शिवदूती तथा परान् कौमारी शक्तिनिर्भिन्ना केचिन्नेषुरमहासुराः ब्रह्माणि मन्त्रपूतेन तोयेनान्ये निराकृताः माहेश्वरे त्रिशूलेन भिन्ना पेतुस्तथा परे वाराहे तुण्डघातेन केचिच्चूर्णे कृता भुवे खण्डं खण्डं च चक्रेण वैष्णव्यादानवाः कृताः वज्रेण चैन्द्रिहस्ताग्र विमुक्तेन तथा परे केचिद्दिने शुरशुराः केचिन्नष्टा महाहवात् भक्षिताश्चापरे काले
शिवदूतिमृगाधिपये। ॐ इति मार्कण्डे पुराणे शावर्णिके मन्वन्तरे देवी महात्म्ये निशुम्भवधो नाम नवमोऽध्यायः। अथ दशमोऽध्यायः। ध्यानम्। ॐ उत्तप्तहेमरुचिरां रविचन्द्रवहने नेत्रां धनुषसरयुताङ्कुशपाशशूलां रम्यैर्भुजैश्च दधतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम्। ॐ ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंहितां हन्यमानं बलं चैव शुम्भं क्रुद्धो ब्रवीद्वचः बलाबले पादुष्टे त्वां मा दुर्गे गर्भमावह अन्यासां बलमाश्रित्य युध्यसे यातिमानिनी। देव्योवाच एक एवाहं जगत्यत्र द्वितीया का मम परा पश्येतादुष्टमज्येव विशन्त्यो मदविभूतयः। ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयां तस्या देव्यास्तनो जगमो रेकैवासीत् तदाम्बिका। देव्योवाच अहं विभूत्या बहुभिः रीहरूपैर्यदा स्थिता तत्संहृतं मयैकैव तिष्ठाम्याजौ स्थिरो भव। ऋषिर्वाच ततः प्रववृते युद्धां देव्या शुम्भस्य चोभयो पश्यतां सर्वदेवानां मसुराणां च दारुणां सर्वरसैस्थितैः शस्त्रैः तथास्त्रैश्चैव दारुणैः। तयोर्युद्धमभूत् भूयः सर्वलोकभयङ्करः दिव्यान्यस्त्राणि शतशो मुमुचे यान्यथाम्बिका बभञ्जतानि दैत्येन्द्रास तत्प्रतिघातकर्तृभिः मुक्तानि तेन शास्त्राणि दिव्यानि परमेश्वरे बभञ्जलीलयैवोग्र हुङ्कारोच्चारणादिभिः। ततः सरस्वतैर्देवे माच्छादयत सोऽसुरः शापि तत्कुपिता देवी धनुषचिच्छेव चेषुभिः छिन्ने धनुषि दैत्येन्द्रास तथा शक्तिमथा ददे चिच्छेद देवी चक्रेण तामप्यस्य करे स्थिताम्। ततः खड्गमुपादाय शतचन्द्रं च भानुमात् अभ्यधावत्तदा देवीं दैत्यानामधिपेश्वरः तस्या पतत एवासु खड्गं चिक्षेप चण्डिका धनुर्मुक्तैः शतैर्बाणैः चर्मचार्ककराम्बलां हताश्वा दैत्यास् छिन्नधन्वा विशारथे जग्राहमुदगरं घोरा मम्बिका निधनोद्यतः चिच्छेदापततस्तस्य
मुदगरं निशितैः शरैः तथापि सोऽव्यधावत्तां मुष्टिमुद्यम्य वेगवान् स्वमुष्टिपातयामास हृदये दैत्यपुङ्गवां देव्यास्तं चापि सा देवी तलेनोरस्य ताडयात् तलप्रहाराभिहतो नीपपातमहीतले स्वदैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगिह्योच्चैर्देवीं गगनमास्थितः तत्रापि सा निराधारा यूधे तेन चण्डिका नियुद्धं खेतदा दैत्यास् चण्डिका च परस्परां चक्रतुः प्रथमं सिद्धा मुनिविस्मयकारकां ततो नियुद्धं सुचिरां कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिच्छेव धरणीतले सक्षिप्तो धरणिं प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया तमायान्तं ततो देवी सर्वदैत्यजनेश्वरां जगत्यां पातयामास भित्त्वा शूलेन वक्षसे स्वागता सुपपातोर्व्या देवी शूलाग्रवीक्षतः चालयन सकलां पृथ्वी साब्दिदीपासपर्वतां ततः प्रसन्नमखिलां हते तस्मिन् दुरात्मनि जगत्स्वास्थमतीवाप निर्मलं चाभवन्नभः उत्पातमेघासोल्काः जे प्राक् संस्थे समं ययोः सरितो मार्गवाहिन्याः तथा संस्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वा ललितं जगुः अबादयंस्तथैवान्ये न नृतुश्चाप्सरो गणाः बभूपुण्यास्तथा वाताः सुप्रभो बुद्धिवाकरः जज्जलुश्चाग्नयः शान्ताः शान्ता दिग्जनितस्वनाः ॐ इति मार्कण्डे पुराणे शावर्णिके मन्वन्तरे देवी महात्म्ये शुम्भवधो नाम दशमोऽध्यायः। अथ एकादशोऽध्यायः। ध्यानम्। ॐ बालार्विद्युतिमिन्दिकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशां भीतिकरां प्रभजे भुवनेश्वीं। ॐ ऋषिर्वाच देव्याः ते तत्र महासुरेन्द्रे सेन्द्रासुरावहनि पुरोगमास्तां कात्यायने तुष्टुपुरुष्टिलाभाद् विकासि वस्त्राब्ज विकासितासा देवे प्रपन्नार्तिहरे प्रसीद प्रसीद मातार्जगतोऽखिलस्य
प्रसीद विश्वेश्वरि पाहि विश्वां त्वमीश्वरी देवी चराचरस्य आधारभूता जगदस्त्वमेका महेश्वरूपेण यथा स्थितासि अपां स्वरूपस्थितया त्वयेतत् दाप्यायते कृष्णमलाङ्गवीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्या समस्तास्तव देवि भेदाः स्त्रियः समस्ता सकला जगत्सु त्वया एकया पूरितमाम्बयैतत् का ते स्तुतिस्ताभ्यपरा परोक्ते सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुता तु यतेका वा भवन्तु परमोक्षयः भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणि नमोऽस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतो शक्ते नारायणि नमोऽस्तुते सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणि नमोऽस्तुते सृष्टि स्थिति विनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमोऽस्तुते शरणागतदीनार्त परित्राणपरायणे शरवस्यार्तिहरे देवी नारायणि नमोऽस्तुते हंसयुक्तविमानस्थे ब्रह्माणि रूपधारिणी कौशाम्भक्षरिके देवी नारायणि नमोऽस्तुते त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमोऽस्तुते मयूरकुक्कुटवृते महाशक्तिधरे नघे कौमारी रूपसंस्थाने नारायणि नमोऽस्तुते शङ्खचक्रगदाश्राङ्ग गृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणि नमोऽस्तुते गृहीतोग्रमहाचक्रे दंष्ट्रोद्धृतवसुन्धरे वाराहरूपिणी शिवे नारायणि नमोऽस्तुते नृसिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तुते किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृतप्राणहरे चन्द्रे
नारायणि नमोऽस्तुते शिवदूती स्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमोऽस्तुते दंष्ट्राकरालवदने शिरोमाला विभूषिणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तुते लक्ष्मी लज्जे महाविद्ये श्रद्धे पुष्टि स्वधे ध्रुवे महारात्रि महाविद्ये नारायणि नमोऽस्तुते मेधे सरस्वती वरे भूतिबाभ्रवितामसि नीयते त्वं प्रसीदेसे नारायणि नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोऽस्तुते एतत्ते वदनं सौम्यां लोचनात्रयभूषितां पातु नः सर्वभीतेभ्यः कात्यायनि नमोऽस्तुते ज्वालाकरालमत्युग्रा मशेषासुरसूदनां त्रिशूलां पातु नो भीतेर्भद्रकाली नमोऽस्तुते हिनास्ति दैत्यतेजांसि श्वनेना पूर्जया जगात् सा घण्टा पातु नो देवी पापेभ्यो न सुतानि वा असुरासिग्वसापङ्गा चर्चितास्ते करोज्ज्वलः शुम्भाय खड्को भवतुं चण्डिके त्वां न सावयां रोगान् शेखान्नपहांसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताश्चाश्रयतां प्रयान्ति एतात् कृतां जात्कदनां त्वयाद्य धर्माद्विषां देवी महासुराणां रूपैरनैकैर्बहुधात्ममूर्ते कृत्वाम्बिके तत् प्रकरोति कन्या विद्यासु शास्त्रेषु विवेकद्वीपे स्वाद्येषु वाक्येषु चकात्वधन्या मम त्वगर्तेति महान्धकारे बिभ्रामयैते तदतीव विश्वां रक्षांसि यत्रोग्रविशाश्च नागाः यत्रारयो दास्युबलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वां परिपासि विश्वां विश्वेश्वरी त्वां परिपासि विश्वां विश्वात्मिका धारयसीति विश्वां विश्वेशवन्द्या भवति भवन्ति विश्वाश्रयाजे त्वयि भक्तिनम्रा देवे प्रसीद परिपालयनोरिभीतेर्नित्यां यथा सुरवधा दधुनैव सद्यः पापानि सर्वजगतां प्रशमां नयासो उत्पाकपाकजनितांश्च महोपसर्गान्
प्रणतानां प्रसीद त्वां देवी विश्वार्तिहारिणी त्रैलोक्यवासिनी मीडे लोकानां वरदा भव। देव्योवाच वरदाहं सुरगणा वरं जनमनसेच्छथ तं वृणोद्भं प्रयच्छामि जगतामुपकारकां। देवाऊचुः शर्वाबाधा प्रशमनां त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्यमथमदवैर्विनाशनां। देव्योवाच वैवस्वतेऽन्तरे प्राप्ते अष्टाविंशतितमे युगे शुम्भो निशुम्भश्चैवान्यान् व्युत्पत्स्येते महासुरौ। नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्थौ नाशयिष्यामि विन्ध्याचलनिवासिनी। पुनरप्यतिरौद्रेण रूपेण पृथिवीतले आस्तिर्जहनिष्यामि वैप्रचित्तांस्तु दानवान् भक्षयन्त्याश्च तनुग्राना वैप्रचित्तान् महासुरान्। रक्तादन्ता भविष्यन्ति डाढवी कुसमोपमाः ततो मां देवता स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ते सततं रक्तदन्तिकाम्। भूयश्च सत्वार्षिक्या मनाभृष्ट्या मनम्भसे मुनिभिः संस्तुता भूमौ शम्भविष्यामि योनिजा। ततः स तेन नेत्राणां निरीक्षिष्यामि जनमुनीम्। कीर्तिष्यन्ति मनुजाः शताक्षिमिति मां ततः ततोऽहमखिलं लोकमात्मदेहसमुद्भवये भरिष्यामि सुरासाकये राभिष्टै प्राणदारकये। शाकाम्भरेति विख्यातिं यदा यस्याम्यहं भुवे तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरां। दुर्गादेवेति विख्यातां तन्मे नाम भविष्यते। पुनश्चाहं यदा भीमां रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां तारकारणात्। तदा मां मुनयः सर्वे स्तोष्यन्त्यानम्रमूर्तयः भीमादेवेति विख्यातां तन्मे नाम भविष्यति। यदारुणाख्यस्त्रैलोक्ये महाबाधा करिष्यति तदाहं भ्रामरं रूपां कृत्वा संख्ये वसत्पदां त्रैलोक्यस्य हितार्थाय वधिष्यामि महासुरां। भ्रामरीति च मां लोकाः तदा तोष्यन्ति सर्वदा। इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहं करिष्यामि संक्षयाम्। ॐ इति स्तुतिर्नामैकादशोऽध्यायः। अथ द्वादशोऽध्यायः ध्यानम्। ॐ विद्युद्दामसमप्रभां मृगपतेः
कंधस्थितां भीषणां कन्याभिकरबालखेटविलसाद् धस्ताभिरासेवितां हस्तैश्चक्रगदाशिखेटविशिखां चापं गुणां तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ॐ देव्यो वाच एभिस्तवैश्च मां नित्यां स्तोष्यन्ति यः समाहितः तस्याहं सकलां बाधां नाशयिष्यामि संशयां मधुकैटवनाशं च महिषासुरघातनां कीर्तयिष्यन्ति ये तद्वाद् वधं शुम्भनिशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमां न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्थानचापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनां शत्रुतो न भयं तस्य दस्युतो वा न राजतः न शास्त्रानलतो योद्धास् कदाचित् सम्भविष्यति तस्मान्ममैतन्माहात्म्यं पठितव्यं समाहितये श्रोतव्यं च सदा भक्त्या परं स्वस्तयनं हितात् उपसर्गानशेषान्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातां माहात्म्यं समयेन्मम यत्रैतत् पठ्यते सम्यग् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितां बलिप्रदाने पूजाया मग्निकार्ये महोत्सवे सर्वं ममैतच्चरिता मुच्चार्यं श्रव्यमेव च जानता जानता वापि बलिपूजां तथा कृतां प्रतिच्छिष्याम्यहं प्रीत्या वह्निहोमं तथा कृतां शरत्काले महापूजा क्रियते या च वर्षिके तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मतप्रसादेन भविष्यति न संशयः श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पतयः शुभा पराक्रमं च युद्धेषु जायते निर्भयः पुमान् रिपवः संक्षयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वतां शान्ति कर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान्मम उपसर्गा समं यान्ति
ग्रहपीडाश्च दारुणाः दुःस्वप्नं च निभिर्दुष्टां सुस्वप्नमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकां संघातभेदे च नृणां मैत्रीकरणमुत्तमां दुर्वृत्तानामशेषाणां बलहानिकरं परां रक्षो भूतपिशाचानां पाठनादेवनाशनां सर्वं ममैतन्माहात्म्यं मम सान्निधिकारकां पशुपुष्पार्घ्यधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैरहर्निशाम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण जा प्रीतिर्मे क्रियते तास्मिन् सकृतसुचरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धे सुचरितं जन्मे दुष्टदैत्यनिबर्हणां तस्मिंश्छुते वैर्कृतां भयं पुंसां च जायते युष्माभिस्तुतये याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वापि दवाग्नि परिवारितः दस्युभिर्वावृतः शून्यां गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो बध्यो बन्धगतोऽपि वा आधुर्नीतो वपातेन स्थितः पोते महार्णवे पतत्सु चापि शास्त्रेषु संग्रामे भृशदारुणे शरबाधासु घोरासु वेदनाभ्यर्दितोऽपि वा स्मरन् ममैतच्चरितां नरो मुच्येत सङ्कटात् मम प्रभावात् सिंहाद्या दस्य भो वैरिणस्तथा दूरादेव पलायन्ते अस्मरतश्चरितं मम ऋषिर्वाच इत्युक्ता सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयता तेऽपि देवा निरातङ्काः स्वाधिकारान् यथा पुरा जज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरिपौयुधे जगद्विध्वंसिने तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये
शेषाः पातालमाययोः एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूपा जगतः प्रतिपालनाम् तैतन्मोह्यते विश्वं सैव विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्णां वृद्धिं प्रयच्छते व्याप्तं तैतत् सकलं ब्रह्माण्डं मनुजेश्वरा महाकाल्या महाकाले महामारी स्वरूपया शैवकाले महामारी सैव सृष्टि भवत्यजा स्थितिं करोति भूतानां शैवकाले सनातनी भवकाले नृणां सैव लक्ष्मीर्वृद्धिः प्रजागृहे शैवाभावे तदा लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्रांश्च मतिं धर्मे गतिं शुभाम् ॐ इति मार्कण्डे पुराणे शावर्णिके मनवन्तरे देवी महात्म्ये फलयस्तुतिर्नाम 12 अथ 13 ध्यानम् ॐ बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशबराभीतेर्धारयन्तीं शिवां भजे ॐ ऋषिर्वाच एतत्ते कथितं भूपा देवी माहात्म्यमुत्तमम् एवं प्रभावा सा देवी यैदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराज शरणं परमेश्वरीम् आराधिता शैव नृणां भोगस्वर्गापवर्गदा मार्कण्डे उवाच इति तस्य वचः श्रुत्वा सूरथः स नराधिपः प्रणिपत्य महाभागां तां ऋषिं संसितव्रतां निर्विन्नोति ममत्वेन राज्यापहरणेन च जगाम सद्यः तपसे स च वैश्यो महामुने सन्दर्शनार्थमम्बाया नदी पुलिन संस्थितः स च वैश्यस्तपस्तेपे देवी सूक्तं परं जपान् तौ तस्मिन् पुलिने देव्याः कृत्वा मूर्तिं महिमयीम्
अर्हणां चक्रतुस्तस्या पुष्पधूपाग्नितर्पणैः निराहारौ यताहारौ तन्मनस्कौ समाहितौ ददतोस्तौ बलिं चैव निजगात्रासिगुक्षिताम् एवं समाराधयतोस्त्रिभिर्वर्षय्यतात्मनो परितुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिका देव्योवाच यत प्रार्थये त्वया भूपा त्वया च कुलनन्दना मतस्तत्प्राप्यतां शर्मां परितुष्टा ददामि तत् मार्कण्डे उवाच ततो बभ्रे नृपो राज्यमभिभ्रंशन्यजन्मनि अत्रैव च निजं राज्ञां हतशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानां बभ्रे निर्मिन्मानसः ममेत्याहमिति प्राज्ञः सङ्गविच्युतिकारकाम् देव्योवाच स्वल्पैरहोभिर्निपते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपुनस्खलितां तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्य जन्मदेवाद्विवस्वतः शावर्णिको नाम मनुर्भवान् भुवि भविष्यति वैश्यवर्जत्वया यश्च वरोऽस्मत्तो विभाञ्छितः तं प्रयच्छामि संसिध्ये तव ज्ञानं भविष्यति मार्कण्डे उवाच इति दत्त्वा तयोर्देवी यथाभिलषितं वरां बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता एवं देव्या वरं लब्ध्वा सूरथः क्षत्रियर्षभः सूर्याजन्मसमासाद्यः शावर्णिर्भविता मनो एवं देव्या परं लब्ध्वा सूरथः क्षत्रियर्षभः सूर्याजन्मसमासाद्यः सावर्णिर्भविता मनुः किलिङ्गो इति मार्कण्डे पुराणे शावर्णिके मनवन्तरे देवी महात्म्ये सूरथवैश्ययोर्वरप्रदानां नाम त्रयोदशोऽध्यायः। अथ सिद्धकुञ्जिका स्तोत्रम्। ॐ शिव उवाच शृणु देवी प्रवक्ष्यामि कुञ्जिका स्तोत्रमुत्तमम् येन मन्त्रप्रभावेन चण्डीजापं शुभो भवेत् न कवचं नार्गलास्तोत्रम् कीलकं न रहस्यकम् न सूक्तं नापि ध्यानं च न न्यासो न च वार्चनम्
कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यतरं देवी देवानामपि दुर्लभम् गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वस्यां स्तम्भनोच्चाटनादिकां पाठमात्रेण संसिद्धे कुञ्जिकास्तोत्रमुत्तमम् ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लौं हुं क्लीं जुं स्वाहा ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हं सं लं क्षं फट् स्वाहा नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिने नमः कैटभहारिण्यै नमस्ते महिषार्दिने नमस्ते शूलहन्त्र्यै च निशुम्भासुरघातिनी जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे ऐङ्कारे सृष्टिरूपायै ह्रीङ्कारे प्रतिपालिका क्लीङ्कारे कामरूपिण्यै बीजरूपे नमोऽस्तु ते चामुण्डा चण्डघाती च ऐकारी वरदायिनी विच्छे चाभयदानित्यां नमस्ते मन्त्ररूपिणी धां धिं धुं धुर्जटे पत्नीं बां बिं बुं बागधेश्वरी क्रां क्रीं क्रूं कालिका देवी सां सिं सुं मे शुभं कुरु हुं हुं हुंकाररूपिण्यै जं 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 जम्भनादिने भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्येते नमो नमः अं कं चं तं तं पं यं सं बिं दुं ऐं बिं हं छं धिजाग्रं धिजाग्रं त्रोटया त्रोटया दीप्तं कुरु कुरु स्वाहा पां पिं पुं पार्वती पूर्णा खां खिं खुं खेचरी तथा सां सिं सुं सप्तती देव्या मन्त्रसिद्धिं कुरुष्व मे इदं तु कुञ्जिकास्तोत्रम् मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यां गोपितं रक्ष पार्वती यास्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्यं जायते सिद्धिरन्येरोदनं यथा इति श्रीरुद्रयामले गौरीतन्त्रे शिवपार्वती संवादे कुञ्जिकास्तोत्रम्।